लक्ष्मीसहस्रे नाम वैभवस्तबकः सप्तदशः धाम्ना दृश्येय राजीव धाम्ना तेन दयालुना अहं नानं जातु चित्यस्य नाम्नां ज्ञानैर् युनक्तिनः धाम्ना दृश्येय राजीव धाम्ना तेन दयालुना अहं नानं जातु चित्यस्य नाम्नां ज्ञानैर्युनक्तिनः कर्णवेन्द्रतनये सति दुःसहैः दुर्नरेन्द्रगुण वर्णनातपैः आर्तया रसनयाद्य शीतलम् कीर्तयामि तव नाम कोमलम् राजीवदेहे वमर्त्य राजीः आजीवयन्ति व्यसनाग्निमग्नः नामानि यः कीर्तयते स धन्यो वै मां अपि माननीयः पञ्चेषु चापलतलायन सिद्धमन्त्रम् घण्टा विशेषनिनदम् कुहना पिशाच्याः कोपानलप्रशम सान्त्ववचो मुरारेः के नाम नाम न जपन्ति तवाब्धिकन्ये आम्ना यद्धजलधेः अमृतं मदम्ब नित्यद्विषां प्रहरणे द्रुहिणास्त्रमन्त्रः नारायणस्य किल नित्यजपस्त्वदीयम् नाम प्रगल्भतमम् अभ्युदयं तनोतु साम्नां जन्मान्तरम् अखिलऋग्वर्गसर्गान्तरं वा पर्यायो वा सकलयजुषाम् प्रक्रियात्
sarvanam vedantanam kimu vinimayo vishrutam vishvamatah divyam bhavyam dishati japatam devi nama tvadiyam nama rakshana savotitam nama rakshanam apekshate rame yastanoti tava namayojanam soyamadbhutam anamayojanah trayantaika pranayimatayas papasartha pratyadesha pramudita maha cetasat sthitasatvah nama shrimat tavakila lafat kirtaya kirtaya Sayanto Matar Muktu Vihita Kutuka Modayante Priyante Bhaswat Varnam Vrishagiri Pater Bhavukam Sanvatate Dhamma Dhamma Sphurati Jalade Putri Namna Cha Nama Ramyam Harmya Kalamati mahi rakshinas shailatungam deeparopam rajanihuvina devi devi pyate kim Apyasmakam vachanam achamatkari kamsari kante prajnasvadyam bhavati bhavati Namadheya Nushankati Karpuradi Thiraparimala Dravya Sachivya Bhumna Nirgandhesyati Api suradhita nimbakashthasya churne ambalakshmi amrita sahabhu abhirajanya kanya padma
विश्वं भरसहचरी पद्म सद्मा रमेति यो नामैवं पिबति भवति नाम नामामृतौघम् तस्यैवापुर् जननि सुलभाम् संसृति श्रांति शांतिम् नमुहुर्बहु मन्महे मनोने नचवाचो जरती रधीमहे प्रयतामहे स्वयं तव नाम हरिणि कीर्तने निरास्यम् अधोक्षजये भवरोगं बहुलङ्घनैरपि तरितुं प्रभवन्ति लीलया तव नामौषध सेविनो नराः नहि नन्तु मनन्तम् ईष्महे न च निर्माण कथापि कर्मणाम् कमले कलिभि निवर्तनम् कलयावस्तव नाम कीर्तनम् विविधानि कधुना तु नाम व्यसनानि अब्धिसुते धुनातु नाम अति यज्जपतः कलावहति स्युरमुन्युर्वः भीकलावहानि राष्ट्र प्रसंग कुजनस्तुति राजकार्य दुस्तर्कवाद परदूषण दोषशान्त्यै नारायण प्रियतमे ननु पावनानि नामानि कीर्तयतु ते मदीया प्रादेश संमित निजोदर पूरणार्थै अत्यर्थं ते दिरनृतैः अधिगह्यमाना निर्वापु निरधिसुते त्वदीयैः आख्याशतैः
अधिमतैः अमृतैर्विवासो अगतिक देहि देहि वचन श्रुति दुःखदशा कुपित निसंपत कर्म दुष्कृत निष्कृतयः भवदभिधा सुधा भवदवानल पापमुषो जननि पुनः पुनः परिपुनन्ति जगन्ति क्रमे श्रुति फणिति स्थिति स्मृति पुराण प्रतिश्रवणे भगवति मादृशाम् जगति न प्रतिभाति गतिः तदपि तव त्वदीय रहितस्य च मामजपो जयति कलौ युगे धियामपि कामद्रुप मनसि जातपाद मनः परितुष्टितरम् जननि समानमेव ननु काम च नाम च ते अतिशयम् आदिमादि अपरमेव तथाप्यते निधनमुपद्रवम् च न कदापि यतः सहते पापाकोप निदार्घ वर्जन कृते अर्जन्य गर्जायते व्याधिं व्यालकुले पतत्पति गरुड वाधूलनाधायते दारिद्र्य द्विरदेन्द्र दारणविधौ सिंहाट्टहासायते पद्मे तावक नाम त्वं श्रुतिनिशि प्रत्यूष वाद्यायते राजीवाय तनेति दैत्यविदुरो रक्षेति लक्ष्मीरिति क्षीराब्धेर्दुहितेति कैटभरिपोर्
Dhara iti Shri Riti Shreya Swadhana Devateti Jagatam Mateti Siteti Cha Pratarna Rupa Mahe Krita Shubhas Cheshmi Namanite Anchat Pancha Shavarnam Arnavasute Swannama Karna Amritam Mahatapani Mahatahanyati Muhur Mushnati Krishna Ankane Akshini Pratirum Dhadam Dhatamasam Geheshu Bhuyesh Tamati Angushchak Pramritaiva Deepakalika Fahanta Nohantikim Avito Mudadhi Kanyake Chikitsyati Marana Jaradi Mayati Mahamayan Maam Paramavishamam Antaram Kashayam Pachati Shutir Bhavadiya Mama Varga Krita Shubhatati Dharitam Kritarthaihi Bhagavati Bhogyam Ativa Pahanamcha Abhidhati Suvarnam Atmavantaha Prashamita Durkati Nama Avakinam Harisakhi Avajuta Kesha Bhumani Namani Aharaharahamutyati Bhakti Rakarnya Danyaha Jahi Dalaya Badhana Chindhi Vinti Kashtam Yamadhata Ratitam Tati Bhuri Bhuri Kriyasam Swapadam Yasanete Charuvarna Suravandosh
अर्थात विशुद्धि हेतु भूता कमले मम कांक्षितानि दुग्धे तव नाम कामधेनु तव दिव्य नाम्नि मधुरेशिलाकृत व्यसने स्थितेऽपि रसनेन्द्रियं मम रमते रमे कथमहो रसान्तरेषु आकर्वासदस्य घटते जलात्मनः वन्द्रामदिव्य कुसुमानि दृढैर्गुणैस्ते संग्रथ्य पूरभ विशेष परिष्कृतानि आमुञ्चताम् इह मदीय सरस्वतीयम् महातर्महापुरुष मानस कञ्जनाय मन्वन्तराण्यम्ब फलं तनीयः तन्वन्ति मन्वन्तर मात्रवर्ती आमुष्मिकं शाश्वतं ऐहिकं वा त्वन्नाम किन्नाम फलं ददत्ते वर्णत्रयात्मा प्रणवस्वनिष्ठाम् वर्णत्रयीमेव पुनातियुक्तम् एकद्विवर्णापि रमे तवाख्या चित्रं पुनीते चतुरोऽपि वर्णानि व्याजादुपात्रमपि वारिधिराजकन्ये त्वन्नाम कामपि ददाति मुदां समृद्धिम् आपीतमुल्बण तपशान्त्यै दूरीकरोति दुरितान्यति वारिगाङ्गम् यो वक्ति देवि पदमेकमपि त्वदीयम् सर्वाणि तस्य हृदि भान्ति सदा
pagani nityo annato drupati reva vashi krita shete kim kurvate purajana iti ka prayatna kripa nidhe yamyadhipadhideyam vato vidheyam tavanamadheyam padmalaye yasya gunodheyam pachelimam vindati bhagadheyam Svannathanamras Svayamuttaram Sati Tavadhidhanam Gunamadadhati Padmekshanat Reyasi Nirviganam Pramanamatra Pranavam Dhanamaha Padme Namram Pamaras Tavatam Praubhim Vityur Naiva namantepcha Chakrivantas Charukarpura churne Bhasmabhyakim Vishmayam prapnuvanti Jahadiha jananitvam Namadheyam vidheyam Jadamatiratiriktam Sharmane karma kuryate Nidhi manavadhi mochair Nishkutastham vihaya Pratibhavanamashankah Pariyate bhikshitum kaha Dayodhe ya tavannamadheya Abhidhasudheyam Yaditam dhayeyam Navajapeyam Kamaleyajeyam Navajapeyam Mahatopi mantrane Sharana varana mantre Sharangina pranakante Parama purushanamnaha Pragupadiyamanam
విషద మహిమ నామ క్షిప్రమేకాక్షరం తే వితరతి జపతామపి ఏకమేవాక్షరం తతి కంఠే కుంఠిత నిస్వనే కఫచయైః అక్షేషు విక్షేపిషు స్యూతే చేతసి యాతనాధిరసుషు క్షిప్రం ప్రతిష్టాసుషు కాయాసాపి సముద్రపుత్రి సమయాభిజ్ఞా రసజ్ఞా మమ త్వన్నామోపహితం హితం జపతు తతి దేవస్య నామ స్వయం అభ్యాసైః పవమాన మంత్ర విపతే అబ్లింగ భంగ్యంతరైః ఆదేశైః అఘమర్షణస్య యమకైః అష్టాక్షరస్యేందిరే గాయత్ర్యా పునరుక్తిభిః పరిపణైః ఓంకార పుంసూక్తయోః శుద్ధిం వ్యాహృతి సోదరైర్ న భజతే కో నామ తే నామభిః ప్రాయశ్చిత్త విశుద్ధ్యై ప్రాయశ్చిత్తం సమస్త పాపానాం గాయతు తవ నామైషా కమలే కలితాన్య నిరసనా రసనా ప్రాయశ్చిత్త విశుద్ధ్యై ప్రాయశ్చిత్తం సమస్త పాపానాం గాయతు తవ నామైషా కమలే కలితాన్య నిరసనా రసనా ఇత్యాత్రేయశ్రీ వెంకటాధ్వరి విరచితే లక్ష్మీసహస్రే నామ వైభవ స్తవకః సప్తదశ సంపూర్ణః